श्रीलिता अष्टोत्तरशतनामवली ॐ शिवायै नमः ॐ भवान्यै नमः ॐ कल्याण्यै नमः ॐ गौर्यै नमः ॐ श्रीकाल्यै नमः ॐ शिवप्रियायै नमः ॐ कात्यायन्यै नमः ॐ महादेव्यै नमः ॐ दुर्गायै नमः ॐ आर्यायै नमः ॐ चण्डिकायै नमः ॐ भवायै नमः ॐ चन्द्रचूडाय नमः ॐ चन्द्रमुख्यै नमः ॐ चन्द्रमण्डलवासिन्यै नमः ॐ चन्द्रहासकराय नमः ॐ चन्द्रहासिन्यै नमः ॐ चन्द्रकोटिभासाय नमः ॐ चिद्रूपाय नमः ॐ चित्कलायै नमः ॐ नित्यायै नमः ॐ निर्मलायै नमः ॐ निष्कलायै नमः ॐ कलायै नमः ॐ भव्यायै नमः ॐ भवप्रियायै नमः ॐ भव्यरूपिण्यै नमः ॐ कलभाषिन्यै नमः ॐ कविप्रियायै नमः ॐ कामकलायै नमः ॐ कामदायिन्यै नमः ॐ कामरूपिन्यै नमः ॐ कारुण्यसागराय नमः ॐ काल्यै नमः ॐ संसारार्णवतारिकायै नमः ॐ दूर्वाभायै नमः ॐ दुष्टभयदायै नमः ॐ दुर्जयायै नमः ॐ दुरितापहारिण्यै नमः ॐ ललितायै नमः ॐ राज्यदायिन्यै नमः ॐ सिद्धायै नमः ॐ सिद्धेस्यै नमः ॐ सिद्धिदायिन्यै नमः ॐ शरद्धत्र्यै नमः ॐ शान्त्यै नमः ॐ अव्यक्तायै नमः ॐ शङ्खकुण्डलमण्डितायै नमः ॐ शारदायै नमः ॐ शङ्कर्यै नमः ॐ साध्व्यै नमः ॐ श्यामलायै नमः ॐ कोमलाकृत्यै नमः ॐ पुष्पिण्यै नमः ॐ पुष्पबनायै नमः ॐ अम्बायै नमः ॐ कमलायै नमः ॐ कमलासनायै नमः ॐ पञ्चबाणस्तुतायै नमः ॐ पञ्चवर्णरूपाय नमः ॐ सर्वेश्वर्यै नमः ॐ पञ्चम्यै नमः ॐ परमायै नमः ॐ लक्ष्म्यै नमः ॐ पावन्यै नमः ॐ पापहारिण्यै नमः ॐ सर्वज्ञायै नमः ॐ वृषभारूढायै नमः ॐ सर्वलोकैकशङ्कर्यै नमः ॐ सर्वस्वतन्त्रायै नमः ॐ सर्वेस्यै नमः ॐ सर्वमङ्गलकारिण्यै नमः ॐ निरवध्यायै नमः ॐ नीरदाभायै नमः ॐ निर्मलायै नमः ॐ निश्चयात्मिकायै नमः ॐ निर्मदायै नमः ॐ नियताचारायै नमः ॐ निष्कामायै नमः ॐ निगमालयाय नमः ॐ अनादिबोधायै नमः ॐ ब्रह्मण्यै नमः ॐ कौमार्यै नमः ॐ गुरुरूपिण्यै नमः ॐ वैष्णव्यै नमः ॐ समयाचाराय नमः ॐ कौलिन्यै नमः ॐ कुलदेवतायै नमः ॐ सामगानप्रियायै नमः ॐ सर्ववेदरूपायै नमः ॐ सरस्वत्यै नमः ॐ अन्तर्यागप्रियानन्दायै नमः ॐ बहिर्यागवरार्चितायै नमः ॐ वीणागानरन्दाय नमः ॐ अर्धान्मीलितलोचनायै नमः ॐ दिचन्दननाग्दाङ्ग्यै नमः ॐ सर्वसाम्राज्यरूपिण्यै नमः तरङ्गीकृतापाङ्गभीक्षारक्षितसज्जनायै नमः ॐ सुधापानसमुद्वेलहेलामोहितदुर्झट्यै नमः ॐ मतङ्गमुनिसम्पूज्यायै नमः ॐ मतङ्गकुलभूषणायै नमः ॐ मकुटाङ्गदमञ्जीरमेखलादामभूषितायै नमः ॐ ऊर्मिका ऊर्मिकाकिङ्किनीरत्नकङ्कणादिपरिष्कृतायै नमः ॐ मल्लिकामालतीकुन्दमन्दाराञ्चितमस्तकायै नमः ॐ ताम्बूलकबलोदं चत्कपोलतलसोभिन्यै नमः ॐ त्रिमूर्तिरूपायै नमः ॐ त्रैलोक्यसुमोहनतनुप्रभायै नमः ॐ श्रीमच्चक्राधिनगरी साम्राज्यश्रीस्वरूपिण्यै नमः इति श्रीलिताष्टोत्तरशतनामावली सम्पूर्णम्